ಸದಾ ಗೋವಿಂದ ನಾಮ ಸಂಕೀರ್ತನೆ ಗೋವಿಂದ ಗೋವಿಂದ ಗೋಪಿಕಾ ಜೀವನಸ್ಮರಣ ಗೋವಿಂದ ಗೋವಿಂದ ನಾರಾಯಣ ಅಖಿಲ ಗುರು ಭಗವನ್ನ ದಶಕ ತೊಂಬತ್ತೆಂಟು ನೈಂಟಿ ಏಟ್ ನಿಷ್ಕ್ರಹ್ಮೋಪಾಸ यस्मिन्नेतद्विभातं यत इदमभवद्येन चेदं य एतत् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते जन्माथो कर्म नाम स्फुटमिह गुणदोषादिकं वान यस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तिररूपोऽपि च बहुतररूपोऽभक्त्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते नोतिर्यञ्चन्नमर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्मजातिं गुणमपि सदसद्वापि रूपमाहुः शिष्टं यत्स्यान्निषेधे सति निगमशतैर्लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते मायां बिम्बितस्त्वं सृजसि महदहङ्कारतन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैरपि सकल स्वप्नसङ्कल्पकल्पम् भूयः संहृत्य सर्वं कमठ इव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते शब्दब्रह्मेति कर्मेत्यणुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यक्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वम् प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते सत्वेन सत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा धत्ते आसावविद्या गुणफणिमतिवद्विश्वदृश्यावभासम् विद्यात्वं सैव याता श्रुतिवचनलवैर्यकृपास्यन्दलाभे संसारण्यसद्य स्तुटनपरश्रुतामेति तस्मै नमस्ते भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते स्वप्नद्रष्टुः प्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वद् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीतः पद्मजाद्याः पुनरुचितबलीनाहरन्ते नुकालम् येनैवारोपितः प्राङ्जपदमपि ते चावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्णकुर्मः प्रणामम् त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रिशानं ऐक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपम् तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरह मनिषं योगभेदैर्भजे त्वाम् सत्यं शुद्धं विबुद्धं जयति तव त्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधिमहिमोल्लासि निर्लीनमन्तः निस्सङ्गानां प्रकाशम् दुर्वारं द्वादशारं त्रिशतपरिमिलत् षष्ठिपर्वाभिवीतं सम्भ्राम्यत् क्रूरवेगं क्षणमनुजगदाच्छिद्य सन्धावमानम् चक्रन्ते कालरूपं व्यथयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयोगात् नारायणा अखिलगुरो भगवन् नमस्ते